सर्वेभ्यः नमस्कारः। शुद्धिकौमुदी कक्षां प्रति भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतनकक्षायां रूपलिङ्गवचनादिदोषाः इति अस्मिन् अध्याये कांश्चन विषयान् वयं दृष्टवन्तः। अतः अग्रे वचनविषये कांश्चन अंशान् अस्मिन् पाठे पश्यामः। एकत्वे एकवचनं, द्वित्वे द्विवचनं, बहुत्वे बहुवचनमिति सामान्यव्यवस्था संस्कृतभाषायाम् अस्ति। किन्तु एतस्याः अपवादाः अपि सन्ति बहवः। व्यावहारिकाः केचन शब्दाः अत्र सङ्गृहीताः। वचनविषये विशिष्य यत्र अस्माकं दोषः भवति तान् कांश्चन शब्दान् वयं पश्यामः। प्राणाः। सः 15 दिनाङ्के प्राणम् अत्यजत्। अत्र प्राणान् अत्यजत् इति वक्तव्यम्। असुपर्यायः प्राणशब्दः बहुवचने एव प्रयोक्तव्यः। एवम् असुशब्दः अपि। तथा च अमरः। पुंसि भूम्यसवः प्राणाः इति। अतः प्राणशब्दः बहुवचने एव प्रयोक्तव्यः। प्राणान् अत्यजत् इत्येव। प्रजाः। प्रजाः इति शब्दं वयं जानीमः। प्रजाः राजानं स्वकष्टं निवेदितवन्तः। अत्र निवेदितवत्यः इति वक्तव्यम्। प्रजाशब्दः नित्यस्त्रीलिङ्गः बहुवचनान्तः च। प्रजाशब्देन अविधेयाः तु पुरुषाः अपि। तथापि प्रजाशब्दः स्त्रियाम् अस्ति इत्यतः तत्सम्बद्धं भूतकृदन्तरूपं स्त्रियाम् एव। प्रजाशब्दः यद्यपि अपत्यार्थकः अस्ति एकवचने, सः अत्र न विवक्षितः। प्रजाः इत्यर्थे प्रजाः इति नित्यस्त्रीलिङ्गं बहुवचनान्तम् इत्यतः निवेदितवत्यः इति प्रयोक्तव्यम्। अप्सराः। उर्वशी नाम अप्सराः भूलोकम् आगता। अप्सरशब्दः सकारान्तः। सः बहुवचने प्रयोक्तव्यः इति एकं मतं। तदनुगुणम् अप्सरसः इति प्रयोक्तव्यं स्यात्। किन्तु बहुवचनं न नित्यम् एतस्य शब्दस्य इति वदति अमरकोशकारः। आपस्सु मनसो वर्षा अप्सराः सिकताः समाः एते स्त्रियां बहुत्वे स्युः एकत्वे प्युत्तरत्रयम् इति। अतः अप्सरसिकता समाशब्दाः एकवचनप्रयोगमपि अर्हन्ति, किन्तु आधिक्येन बहुवचनमेव प्रयुज्यते। सिकता शब्दविषये अत्र उक्तं। सिकताः। नद्याः सिकतायां बालाः क्रीडन्ति। सिकता शब्दस्य एकवचनम् अत्र प्रयुक्तम्। बहुवचनप्रयोगे सिकतासु इति स्यात्। सिकता शब्दस्य एकवचनप्रयोगोऽपि अस्ति इति पूर्वम् अस्माभिः दृष्टम्। अतः उभयतापि एकवचनान्तप्रयोगः अथवा बहुवचनान्तप्रयोगः सिकतायामिति वा सिकतासु इति वा भवितुम् अर्हति। महाभाष्यकारः पतञ्जलिः अपि एकवचनान्तं प्रयुक्तवान् दृश्यते। एका च सिकता तैलदाने असमर्था इति प्रयोगः अस्ति। अक्षताः। विवाहदिने बान्धवाः अक्षतं विकिरन्ति। अक्षतम् इति एकवचनं दुष्यति। अक्षतान् इति बहुवचनं युज्यते। जातौ एकवचनम् इति पक्षम् आश्रित्य एकवचनम् इति वक्तुं न शक्यते। तस्य समर्थनं न भवति। अक्षतशब्दः पुंसि बहुत्वे च नियतः। अमरकोशे उक्तं पुंभूम्नि च अक्षताः इति। अतः अक्षतान् इति बहुवचनान्तप्रयोगः एव साधुः। एते शब्दाः प्रायः अस्माभिः दैनन्दिनव्यवहारे प्रयुज्यन्ते।
अन्ये केचन शब्दाः दैनन्दिनव्यवहारे तथा प्रयोगे न सन्ति, तथापि तेषां वचनविषये बहुधा सन्देहः भवति। तादृशान् शब्दान् पश्यामः। दाराः। दशरथस्य दाराः कौसल्या। स्त्र्यर्थवाची अपि दारशब्दः पुंसि बहुत्वे च। एतस्य शब्दस्य वैशिष्ट्यं नाम अयं शब्दः पुल्लिङ्गे अस्ति, नित्यबहुवचनान्तः, अतः दाराः इत्येव। दाराः इत्यस्य पत्नी भार्या इति अर्थः। कोशेऽपि उक्तं भार्या जायाथ पुंभूम्नि दाराः इति। लाजाः। कन्याः लाजैः वधूवरौ विकिरन्ति। लाजशब्दः अपि पुल्लिङ्गे अस्ति, नित्यबहुवचनान्तश्च। लाजाः पुंभूम्नि चाक्षताः इति अमरकोशे उक्तम्। आपः। जलम् इत्यर्थः अप्शब्दः, तस्य बहुवचनान्तं रूपम् आपः इति। इमाः आपः। अप्शब्दः स्त्रीलिङ्गः, नित्यबहुवचनान्तः, तथा हि कोशः आपस्त्रीभूम्नि वार्वारि इति प्रसिद्धम् अस्ति। सुमनसः। पुष्पम् इत्यर्थं द्योतयति अयं शब्दः। स्त्रियः सुमनसः इच्छन्ति। सुमनः पुष्पवाचकः, सः सकारान्तः स्त्रीलिङ्गः, नित्यबहुवचनान्तः च। वृष्टिः इत्यर्थकः वर्षाशब्दः। वृष्टिः इति न, वर्षऋतुपर्यायः वर्षाशब्दः। वर्षासु बालाः क्रीडन्ति। वर्षऋतुपर्यायः वर्षाशब्दः स्त्रीलिङ्गः, नित्यबहुवचनान्तश्च। स्त्रियां पुंभूनि वर्षाः इति अमरकोशे उक्तम्। रामायणे किष्किन्धाकाण्डे वर्षास्व च सुक्षेत्रे सर्वं सम्पद्यते मयि इति उक्तम्। वर्षासु इति प्रयुक्तम्। वर्षाभ्यः ठक् इति पाणिनिः अपि 4थे अध्याये सूत्रं कृतवान्। अतः वर्षऋतुपर्यायः यः वर्षाशब्दः सः स्त्रीलिङ्गः, नित्यबहुवचनान्तः च। वर्षाशब्दः ऋतुवाचकः। वृष्टिशब्दः वर्षणार्थकः। वृष्टिपर्यायः यः वर्षशब्दः अस्ति सः पुल्लिङ्गे नपुंसके च। अथ वृष्टिर्वर्षमस्त्री केचिदिच्छन्ति वर्षणम् इति। अतः एवं निर्णयः कर्तुं शक्यते। वर्षशब्दः ऋतुवाचकः चेत् स्त्रीलिङ्गः बहुवचनान्तश्च, वृष्टिवाचकः चेत् पुल्लिङ्गः नपुंसकः वा इति वर्षशब्दस्य विषये चिन्तनम्। गतासु समासु सः प्रगतिम् असाधयत्। समाशब्दः स्त्रीलिङ्गः, बहुवचनान्तः च। अस्त्रीशरत्समाः इति अमरकोशे उक्तम्। अमरकोशव्याख्याने लिख्यते बहुवचननिर्देशात् प्रायेण अयं बहुवचनान्तः इति ध्वनयति, क्वचित् वचनान्तरमपि समां समां विजायते इति पाणिनिसूत्रम्। समायां समायामिति तत्र भाष्यमपि दृश्यते। अतः एकवचनान्तप्रयोगेण दोषः नास्ति, किन्तु बहुवचनान्तप्रयोगः शिष्टसम्मतः इति। शिष्टसम्मतं रूपमेव अस्माभिः प्रयोक्तव्यम्। जलौकाः। जलौकसः दृष्ट्वा बालाः भीताः। जलौकशब्दः सकारान्तः, सः नित्यबहुवचनान्तः। अमरकोशे उक्तं स्त्रियां भूम्नि जलौकसः इति। जलौका इति आकारोऽन्तोऽपि अस्ति एतस्मिन् अर्थे, सः तु सर्ववचनान्तः। पांसवः। पांसुभिः आकीर्णः अस्ति मार्गः। पांसवः नाम धूलयः। पांसुशब्दः पुंसि, प्रायः सः बहुवचनान्तः। निरुक्ते उक्तं पांसवः कस्मात् पादैः सूयन्ते।
इति निर्वचनं दर्शितम्। अतः पांसवः इति बहुवचनं। सक्तवः यवाः भर्जनेन धानात्वम् अप्नुवन्ति तेषां चूर्णमुच्यते सक्तवः इति। यवप्रस्थन्तु तं सक्तून् अकुर्वत तपस्विनः इति महाभारते श्लोकः अस्ति। अयं शब्दः पुंसि बहुवचने च धानाचूर्णं तु सक्तवः इति नाममालायाम् अमरकोशेऽपि करम्भो दधिसक्तवः इति। अतः सक्तुशब्दः बहुवचनान्तः। धानाः याज्ञिकाः धानाभिः जुह्वति। हृष्टः यवः धानाः इति उच्यते। अयं शब्दः स्त्रीलिङ्गे अस्ति। अमरकोशः धाना भृष्टयवे स्त्रियः इति। शाटिका दशाभिः शोभन्ते। दशा नाम वस्त्रान्तभागः। सः स्त्रीलिङ्गः बहुवचनान्तः च। तथा च स्त्रियां बहुत्वे वस्त्रस्य दशाः इति अमरकोशः। आव्यः आव्यः नाम प्रसववेदना। ततोऽनन्तरमावीनां प्रादुर्भावः इति चरके शारीरक अध्याये। अयं शब्दः अपि बहुवचने स्त्रियां च प्रयुज्यते। अर्भस्पन्दनमावीनां प्रणंशः इति सुश्रुतप्रयोगः अपि अत्र उपोद्बलकः अस्ति। गृहाः इमे नो गृहाः यावत् प्रविशामि इति मुद्राराक्षसे प्रथमाङ्के। पुल्लिङ्गः गृहशब्दः बहुवचनान्तः एव। गृहाः पुंसि च भूम्न्येव इति अमरकोशः। पुल्लिङ्गविशिष्टस्य गृहशब्दस्य सद्म कलत्रं चेति अर्थद्वयमपि अस्ति। तथा हि मेदिनी गृहाश्च पुंभूम्नि कलत्रेऽपि च सद्मनि इति। अतः गृहम् इत्यर्थे गृहशब्दः अन्यः अस्ति। सः पुल्लिङ्गे बहुवचनान्तश्च सः शब्दः। गृहम् इति अपरः शब्दः यः प्रसिद्धः अपुंसकलिङ्गविशिष्टः स तु अस्त्येव, तस्य बहुवचनान्तता इति न। गृहम् इति एकवचनमेव। शोभनाः गन्धाः यस्य सः सुगन्धः आपणः। गन्धशब्दः द्रव्यवाची अपि। गन्धवान् इति अर्थः। गुणवचनेभ्यो मतुवो लुकिष्ठः इति लोपः लुक् भवति। द्रव्यवाचित्वे तस्य बहुवचनत्वम्। गन्धस्तु सौरभेन्द्रत्वे गन्धके गर्भलेशयोः स एव द्रव्यवचनो बहुत्वे पुंसि च स्मृतः इति कोशात्। सिद्धान्तकौमुद्याः बालमनोव्याख्यायाम् एषा पङ्क्तिः द्रष्टुं शक्यते। एतानि कानिचन उदाहरणानि बुद्धिवैषद्याय अत्र दर्शितानि। एतेषु केषाञ्चन बहुवचनत्वम् उक्तं चेदपि नित्यबहुवचनत्वं क्वचित् न दृश्यते। अतः बहुवचनत्वं प्रायिकं स्यात्। एतेषां प्रयोगावसरे विस्तरेण कोशपरिशीलनं निश्चयेन करणीयम्। एतावत्पर्यन्तं ये विषयाः उक्ताः तत्र क्वचिदपि सन्देहः सन्ति चेत् कृपया हस्तम् उत्तोलयन्तु, नो चेत् अग्रे गच्छामः।
सुन्दररामन् महोदय, सुन्दररामन् महोदय कृपया प्रश्नं पृच्छतु। तस्य ध्वनिः अस्माभिः न श्रूयते। निवेदिता महोदय, प्रश्नं पृच्छतु। दानाः इति चेत् किं तत्र दृष्टाः यवः इति उक्तवान्, तदपि किं? यवः इति प्रसिद्धं यद् धान्यमस्ति, यवः इति प्रसिद्धं धान्यमस्ति, तस्य धान्यस्य यदा भर्जनं क्रियते, भर्जनम् इति अर्थः भृष्टः इत्यस्य, यदा तस्य भर्जनं क्रियते तस्य नाम धानाः इति। अस्तु। अग्रे गच्छामः। अन्ये केचन शब्दाः सन्ति, तेषां वचनविषये वयं पश्यामः। आत्मशब्दस्य एकवचनता। तेन आत्मना कृतं कार्यं श्रेष्ठं। ते आत्मना कृतं कार्यं श्रेष्ठम् अमन्यन्त। ते स्वस्य दोषान् ज्ञातवन्तः। ताः आत्मानं धन्यम् अमन्यन्त। अत्र प्रथमे वाक्ये आत्मशब्दः एकवचनान्तः, कर्तृपदं तु बहुवचनान्तम्। द्वितीये वाक्ये स्वशब्दः एकवचनान्तः, कर्तृपदं बहुवचनान्तम्। तृतीये वाक्ये आत्मशब्दः पुंसि एकवचनान्तः, कर्तृपदं स्त्रियां बहुत्वे च। एतेषु वाक्येषु आत्मभिः कृतं स्वेषां दोषान् इत्येवमादिक्रमेण आत्म स्वशब्दादीनां बहुवचनान्तता युक्ता खलु इति सन्देहः स्यात् कदाचित्, किन्तु तेषाम् एकवचनान्तत्वेन एव प्रयोगः इति संस्कृतशैली। तृतीये वाक्ये कर्तृपदस्य स्त्रीत्वे बहुत्वे च सत्यपि आत्मशब्दस्य पुंस्त्वम् एकत्वं च यदस्ति तदपि युक्तमेव। आत्मशब्दस्य यथा तथैव आत्मवाचिनः स्वशब्दस्यापि एकवचनान्तप्रयोगः एव साधुः। सिद्धान्तकौमुद्यामपि पङ्क्तिः दृश्यते, आत्मवाची स्वशब्दः पुंसि एव इति, प्रत्ययस्थात् इति सूत्रे। विशिष्य कर्तुः बहुत्वे सति आत्मशब्दः यत्र प्रयुज्यते तत्र जागरूकता आवश्यकी। मन्यन्ते सन्तमात्मानम् असन्तमपि विश्रुतम् इति महाभारते प्रयोगः। पादादीनां द्वित्वं। वयं पादाभ्यां गच्छामः, वयं कर्णाभ्यां शृणुमः, वयं ते बाहुभ्याम् उन्नयन्ति, श्रान्ता वयम्, अग्रतः न प्रयातः चरणौ अस्माकम्। एतेषु वाक्येषु पादकर्णबाह्वादीनां द्विवचनान्तता श्रूयते। यद्यपि एते शब्दाः बहुभिः अभिसम्बद्धाः भवन्ति, यतः कर्तृपदं बहुवचनान्तम्, तथापि तेषां द्विवचनप्रयोगः एव लोके प्रशस्यते।
एतद्विषये वामनः वदति स्तनादीनां द्वित्वविशिष्टा जातिः प्रायेण इति। शिष्टपरम्परा अपि एतदनुसारिणी एव दृश्यते। पादेन गच्छति इति वाक्ये श्रुते जन्तुः यः गन्ता अस्ति गन्तुः खञ्जता प्रतीयते एव। पादैः गच्छति इति वचनं श्रुतिकटुतां स्मारयति। द्विवचनमेव इच्छति लोकः। अत एव चारैः पश्यन्ति राजानः चक्षुर्भ्याम् इतरे जनाः इति प्रयोगः सङ्गच्छते। वामनः स्वसूत्रे प्रायेण इति वदन् बहुवचनप्रयोगाणां सद्भावमपि सङ्केतयति। शूरबाहुलोकोऽयं लम्बते पुत्रवत्सला इति भारते महाभारते, पातुकामेषु वत्सेषु मातॄणां शातितास्तनाः इति रामायणे, इतरत्र चापि बहुवचनप्रयोगोऽपि दृश्यते। तथापि द्विवचनप्रयोगः एव प्रशस्यते। आत्मनि बहुवचनं। कश्चित् अतिथिः दिनद्वयम् उषित्वा प्रतिगच्छन् वदति साधयामो वयम् इति। यतिवरः कश्चन राजानं वदति वयमिह परितुष्टा वल्कलैः त्वं दुकूलैः इति। यो यत्र अप्रधानं भवति सः गुणभूता वयमत्र इति। प्राक्रीताच्छः इति सूत्रे भाष्यकारस्य उक्तिः। येषु त्रिषु अपि उदाहरणेषु एकत्वविशिष्टः वक्ता आत्मनि बहुत्वम् आरोपितवान् दृश्यते। एतादृशाः प्रयोगाः शिष्टसम्मताः एव। अतः एतादृशानां प्रयोगे न कोऽपि दोषः। अस्मदोद्वयोश्च इति सूत्रमपि अत्र प्रमाणम्। अतः अहं गच्छामि आवां गच्छावः इति वाक्ययोः स्थाने वयं गच्छामः इत्यादीनि वाक्यानि अपि वक्तुम् अर्हति। सर्वेपि वक्तुम् अर्हन्ति। व्याख्येयार्थबहुत्वेन बहुमानेन चात्मनः व्याख्यात्रात्मन्यथारोप्य बहुत्वं तु प्रयुज्यते। यथा हि निधिमासाद्य प्रयुञ्जानस्तु दृश्यते एते वयं समर्थ्यर्थाः देवोऽस्मासु प्रसीदतु इति वेदार्थदीपिकायां श्लोकः दृश्यते। अतः आत्मनि बहुवचने दोषः नास्ति। जातौ एकवचनं। सः आपणतः तण्डुलम् आनीतवान्। सः आपणतः तण्डुलान् आनीतवान्। अत्र प्रथमे वाक्ये तण्डुलम् इति एकवचनान्तप्रयोगः। द्वितीये वाक्ये तण्डुलान् इति बहुवचनप्रयोगः। साधुत्वं तु उभयता अपि। तण्डुलः नाम निस्तुषः व्रीहिः। सः लघ्वाकारकः। अतः कोऽपि तादृशम् एकम् आनेतुं न अर्हति। एवं सति एकवचनान्तप्रयोगः किं युज्यते इति सन्देहस्य अवसरः भवति। तण्डुलगता तण्डुलरूपा जातिः एका एव। तत् एकत्वं मनसि निधाय एकवचनान्तप्रयोगः। तण्डुलानां बहुत्वम् अवलम्ब्य बहुवचनप्रयोगः अपि सम्भवति। अतः उभयतापि प्रयोगः भवति। सर्वशब्दः एकवचनान्तः अपि। सर्वे सदस्याः कार्यक्रमे उपस्थिताः आसन्। सर्वः सदस्यः प्रतिज्ञावचनम् उच्चारितवान्। अत्र वाक्यद्वयमस्ति। प्रथमे वाक्ये सर्वशब्दः बहुवचनान्तः प्रयुक्तः। द्वितीये वाक्ये सः एव एकवचनान्तः प्रयुक्तः। सर्वशब्दस्य बहुवचनोपेतस्य प्रयोगः सर्वासु भारतीयभाषासु सहजः। अतः तादृशप्रयोगः विना विरोधं सर्वैः अङ्गीक्रियते। किन्तु एकवचनान्तप्रयोगविषये विवादः अस्ति। कथमिति जिज्ञासा।
एतद्विषये सिद्धान्तकौमुद्याः व्याख्याने बालमनोरमा व्याख्याने एवम् उक्तम्। न च सर्वशब्दस्य बहुत्व व्यापक सर्वात्मक धर्मविशेष प्रवृत्तिनिमित्तत्वात् बहुवचनमेव न्याय्यम् इति। सर्वशब्दः बहु अवयव आरब्ध समुदाये वर्तते। तत्र यदा अनुद्भूत अवयवः समुदायः विवक्षितः तदा भवति एकवचनं। सर्वो लोकः इति तत्र एकवचनमेव। अनुद्भूतत्वम् अविवक्षितसंख्याकत्वम्। यदा तु अनुद्भूत अवयवकौ समुदायौ तदा द्विवचनं। सर्वो व्यूहमिति उदाहरणम्। अत्र समुदायस्य अवयवाः सन्ति चेदपि व्यूहः इति एकमेव दृश्यते इत्यतः तत्र व्यूहौ इति द्विवचनम्। यदा तु उद्भूत अवयवसमुदायः जनाः सर्वे जनाः इति तदा बहुवचनम्। तस्य तात्पर्यम् एवम्। सर्वशब्दः बहुभिः अवयवैः युक्तः। अवयवगतसंख्याः यदा मनसि भवन्ति तदा बहुवचनं। यदा अवयवगतसंख्यायाः विवक्षा नास्ति तदा समुदायगतम् एकत्वम् अवलम्ब्य एकवचनम्। एवमेव द्विवचनस्थले प्राचीनप्रयोगाः अपि सन्ति एव। सर्वः स्वार्थं समीहते, न हि सर्वः सर्वं जानाति, सर्वस्य द्वे इति पाणिनिसूत्रम्। प्रायः बहुधा वयं प्रयोगं कुर्मः। इदानीम् अध्यक्षमहाभागः भाषणं करोति। इदानीम् अध्यक्षाः भाषणं कुर्वन्ति। अत्र प्रथमे वाक्ये आदरसूचनाय महाभागशब्दः प्रयुक्तः। एकवचनान्तता अपि प्रयुक्ता। द्वितीये वाक्ये बहुवचनान्तप्रयोगः कृतः आदरोद्देशेन। वर्य, महाभाग, महाशय प्रभृतयः आदरं द्योतयन्ति। अतः आदरार्थे तेषां प्रयोगः युक्तः एव। व्यक्तेः एकत्वम् अवलम्ब्य एकवचनान्तप्रयोगः। एकवचनान्तप्रयोगः आदरं नाशयति इति कुत्रापि निर्दिष्टं नास्ति। अतः आदरार्हे जने एकवचनान्तप्रयोगः न कदापि दुष्यति। आदरार्हेषु जनेषु एकवचनान्तप्रयोगः बहुधा दृश्यते संस्कृतसाहित्ये। अतः एषा प्रयोगपरिपाटी शिष्टसम्मता एव। द्वितीये वाक्ये आदरदर्शनाय बहुवचनान्तता प्रयुक्ता। प्रादेशिकभाषासु आदरद्योतनाय बहुवचनान्तप्रयोगः क्रियमाणः दृश्यते। तां परिपाटीम् अनुकुर्वन्तः बहवः आदरदर्शनाय बहुवचनान्तत्वं प्रयुञ्जते। तादृशप्रयोगस्य आवश्यकता नास्ति। किन्तु एकत्वविशिष्टे जने बहुवचनान्तप्रयोगः संस्कृतभाषायां नास्ति इति न। आचार्यः आगतः इत्यर्थे तथा प्रयोगः श्रूयते। नागेशभट्टः लघुमञ्जूषः इति ग्रन्थे संख्याविचारप्रकरणे एतं प्रयोगं दर्शयति। यत्र कोशाद्युदासीनं तत्र यथेच्छम् एकस्मिन्नपि आचार्य आगतः इति प्रयोगः इति सः वदति। अतः उभयतापि प्रयोगः अस्ति। अतः बहुवचनान्तप्रयोगः अशिष्टः इति वक्तुं न शक्यते। एवं तर्हि व्यवहारे एकवचनान्तप्रयोगस्य अनुकरणं वरम् उत बहुवचनान्तस्य इति चेत् एकवचनान्तप्रयोगस्य इति उत्तरम्। बहुवचनान्तप्रयोगमोहस्य त्यागः परम्। एकवचनान्तप्रयोगः एव संस्कृते बाहुल्येन इत्यतः तस्यैव अनुसरणं श्रेयसे। एकवचनान्तप्रयोगः आदरहानिं कुर्यात् इति शङ्का न करणीया। एतदत्र स्मर्तव्यम्। गुरौ आत्मनि बहुवचनम् इति वसंसृत्य आचार्याः आगताः, वयमिह वरतुष्टाः इत्यादि साधयामो इत्यादि प्रयोगाः प्राचीनैः कृताः दृश्यन्ते। सर्वत्र बहुवचनान्तप्रयोगः नास्ति इति एतावान् विषयः वचनविषये उक्तः। अग्रे
इतोपि केचन विषयाः सन्ति। तस्मात् पूर्वम् एतावत्सु उक्तेषु अंशेषु यदि कस्यापि सन्देहः अस्ति तर्हि प्रष्टुम् अर्हन्ति। यदि प्रश्नाः न सन्ति वयम् अग्रे गच्छामः। कर्तृकर्मणोः बहुत्वेऽपि क्रियापदस्य एकवचनान्तता। रामः लक्ष्मणः सीता च गच्छति अथवा गच्छन्ति। अत्र रामः लक्ष्मणः सीता च इति कर्तारः त्रयः। समुदितानाम् एतेषां त्रयाणामपि क्रियायां यदा अन्वयः इष्यते तदा क्रियापदस्य बहुवचनत्वम्। गच्छन्ति इति प्रयोगः। यदा चकार प्रयोगबलात् एकैकस्यापि क्रियायां स्वातन्त्र्येण अन्वयः तदा क्रियापदस्य एकवचनत्वमपि सङ्गतम् एव। अतः गच्छति इति एकवचनान्तप्रयोगः अपि साधुः। किं प्रमाणम् एतादृशस्य प्रयोगस्य इति चेत् श्लोकं पश्यामः। आदित्यचन्द्रावनलो निरश्च द्यौर्भूमिरापो हृदयम्यमश्च अहश्च रात्रिश्च उभे च सन्ध्ये धर्मश्च जानाति नरश्च वृत्तम् इति जानाति इति एकवचनप्रयोगः कृतः दृश्यते। अत्र कर्तृपदानि बहूनि तथापि क्रियापदम् एकवचनान्तम् एव। तस्मात् ब्राह्मणराजन्यौ वैश्यश्च न सुरां पिबेत्। पिबेतिति एकवचनान्तप्रयोगः अत्रापि अस्ति। कर्तारः बहवः सन्ति चेदपि एकवचनान्तत्वं दृश्यते। तस्य राज्यञ्च कीर्तिश्च प्रतापश्चापि वर्धते इति एकवचनं दृश्यते। चरशरीरावयवाः स्वभावो धातवः क्रियाः लिङ्गं प्रमाणं संस्कारो मात्रा चास्मिन् परीक्ष्यते इति एकवचनं। महाभाष्यप्रयोगः अपि अपरं प्रमाणम्। अभ्यासेत्युक्ते क्रिया निर्दिष्टा कर्तृकर्मणि गुणश्च निर्दिष्टः इति एकवचनं। यथा कर्तरि प्रयोगे तथा कर्मणि प्रयोगे अपि। अतः चकारप्रयोगबलात् एकैकस्यापि क्रियायाम् अन्वयः यदा भवति तदा क्रियापदस्य एकवचनत्वम् अपि सम्भवति। दम्पती शब्दः प्रसिद्धः अस्ति। बहुत्र दोषः भवति इत्यतः अयं शब्दः विशेषेण स्वीकृतः। अद्य कार्यक्रमे दम्पती आगता आसीत्। अत्र दम्पती आगतौ आस्ताम् इति द्विवचनान्तप्रयोगः साधुः। दम्पती इत्येषः ईकारान्त एकवचनान्तः न, ईकारान्त द्विवचनान्तं रूपं तद्। जाया च पतिश्च इति विग्रहः। जायाशब्दस्य दम् भावः प्राप्यते। तस्मात् दम्पती इति द्विवचनान्तं रूपं सिद्धं भवति। अन्यच्च आगता इति स्त्रीलिङ्गप्रयोगः अपि अत्र दुष्यति। अतः दम्पती आगतौ आस्ताम् इत्येव प्रयोक्तव्यम्। अद्य कार्यक्रमे दम्पतयः आगताः आसन्। एतत् साधुवाक्यं। दम्पतयः इति रूपं युक्तं। किन्तु विग्रहवाक्यं कथं वक्तव्यं? पतिपत्नी युगलानि बहूनि आगतानि आसन् इति वक्तुः तात्पर्यं तु अवगम्यते एव। युगलभावं मनसि निधाय दम्पती च इति विग्रहवाक्यं न वक्तव्यम्। जायाश्च पतयश्च इति विग्रहवाक्यं वक्तव्यम्।
कार्यक्रमं रघुनाथदम्पती आगतौ आस्ताम्। अयुक्तं वाक्यमेतत्। भाषान्तरस्य अनुकरणं पूर्वद्भिः अविचार्यक्रियमाणः अयं प्रयोगः असाधुः। दम्पती इत्यत्र द्वौ स्तः। तयोः अन्यतरः एव रघुनाथः पतिशब्दवाच्यः। यदि पतिः रघुनाथः नाम्ना निर्दिष्टुमिष्यते तर्हि सपत्नीकः रघुनाथः आगतः आसी इति, अथवा रघुनाथः तत्पत्नी च आगतौ आस्ताम् इति वा वाक्यप्रयोगः भवितुम् अर्हति। लक्ष्मीः रघुनाथश्चेति दम्पती आगतौ आस्ताम् इति वा, लक्ष्मीरघुनाथौ दम्पती आगतौ आस्ताम् इति वा प्रयोगः सम्भवति। कस्मिंश्चित् ग्रामे कृषकदम्पती वसतः स्म। न कोऽपि दोषः अत्र। कृषकौ च तौ दम्पती च कृषकदम्पती। कृषकशब्दः विशेषणम्। पूर्वतने उदाहरणे रघुनाथपदं विशेषणं न, अतः तत्र दोषः उक्तः। कार्यक्रमे दम्पतीगणः उपस्थितः आसीत्। दम्पतिगणः इति प्रयोगः साधुः। जाया च पतिश्च दम्पती, जायाश्च पतयश्च दम्पतयः, तेषां दम्पतीनां गणः दम्पतिगणः। षष्ठी तत्पुरुषः। पूर्वपदस्य विभक्तेः लोपः, तस्मात् दम्पतिगणः इति रूपम्। पूर्वपदस्य अन्ते स्थितस्य इकारस्य दीर्घः न केनापि सूत्रेण विहितः। दम्पती इत्यस्य इकारान्तद्योजनान्तत्वं विस्मृत्य भ्रान्त्या ईकारान्तत्वं विचिन्त्य दम्पतीगणः इति प्रयोगः कृतः स्यात्। अतः दोषः। दम्पतिगणः इति प्रयोगः करणीयः। एतावत्पर्यन्तं रूपलिङ्गवचनादिदोषाः इति अस्मिन् द्वितीये अध्याये बहून् अंशान् वयं दृष्टवन्तः। अग्रिमः अध्यायः स्त्रीप्रत्ययगताः दोषाः इति तृतीयः अध्यायः। तम् अध्यायं वयम् अग्रिमकक्षायां पश्यामः। उक्तेषु अंशेषु कुत्रापि सन्देहः चेत् प्रष्टुमर्हन्ति, अथवा अस्य एतं सङ्केतं प्रति सन्देहम् अपि प्रष्टुं पत्रद्वारा प्रष्टुम् अर्हन्ति। एते सर्वेऽपि पाठाः अस्मिन् जालपुटे उपलभ्यन्ते इति भवन्तः जानन्ति एव। एतां कक्षाम् अत्र समापयामः। सन्देहाः सन्ति चेत् प्रष्टुमर्हन्ति। यदि सन्देहाः सन्ति कृपया पृच्छन्तु, नो चेत् अग्रिमकक्षायाम् अग्रिमम् अध्यायं पश्यामः। सर्वेभ्यः नमस्कारः। अग्रिमकक्षायां पुनः मिलामः।